प्रपद्य मनोजज प्रपद्य साम प्राणं प्रपद्य चक्षुश्रोत्रं प्रपद्य वागज साधनं प्राणपन्नः स्वाहा। जन्मं छिद्रः चक्षुश्रोत्रे मनः बातद्रोणं बृहस्पति मन्मेत ददात सन्न भवतु भुवन संजस्मित् स्वाहा। ओं भूं भुवः स्वः कानश्चित्रावभागति सदा वृद्धस्य काकासजिष्टया वृतः हस्तसुतमलामागुष्टमसन्दन्तः सदारुजे वसुः स्वाहा। आविष्णं सखिनामवितं दरितृणं सदन्न भवासिद्धिभिः स्वाहा। यातन्नतव्यं प्रमं दशदृसन्नं काष्ठं दिव्यावरः स्वाहा। इन्द्रविश्वराजति सन्नास्तुं दिवं दशः चतुष्पदेः स्वाहा। सन्नमित्रं सवर्णः सन्न भवत तर्जमा सन्नो इन्द्र बृहस्पति सन्न भवतरुक्रमः स्वाहा। सन्न पादपवादक सन्न स्तब्ध सज्ज सन्न कनिकृन्द देवः पर्जन्यो विवर्षतु स्वाहा। आहानि सम्भवन्तु न सङ्कुरात्रे प्रतिदीयतं सन्नो इन्द्र की भवातमाभिः सन्नो इन्द्र वरुणत्तिभिः सन्नो इन्द्र पुषाण बाधसद्दसमित्रः समापितांसजः स्वाहा। सन्नतवीरविष्टयः भवन्तु पितये सज्जरभिः सवन्तु नः स्वाहा। सन्नः पृथ्वीनवावनुख्यरणविषये चानसर्मः सप्रताः स्वाहा। अपाहिष्टामः भुवस्थान उच्यतदातनमारणाय चिकित्से स्वाहा। जवशिवकुमारस्य सभ्यः राजते हनोः सभिर्वमात्रमः स्वाहा। तस्मा अरङ्गमावह तस्याख्यायतन जिन्नत अवजनः यथा जतनः स्वाहा। वन्दे शान्तिरोन्ते शान्ति पृथिव्याः शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्ति ईश्वरदेवः शान्ति ब्रह्म शान्ति सर्वं शान्तिः शान्तिरेव शान्ति सामा शान्तिः स्वाहा। भूते द्रोहमां मित्रस्य महाचक्रेण सर्वभूतानि समीक्षाय मित्रस्य।